सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वानशेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः। सङ्कल्प प्रभवान् कामान् त्यक्त्वा सर्वान् अशेषतः मनसा एव इन्द्रियग्रामं विनियम्य समन्ततः। सङ्कल्पप्रभवान् कामान् सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वानशेषतः त्यक्त्वा सर्वानशेषतः मनसैवेन्द्रियग्रामं मनसैवेन्द्रियग्रामं विनियम्य समन्ततः विनियम्य समन्ततः। सङ्कल्पप्रभवान् कामांस्त्यक्त्वा सर्वानशेषतः सङ्कल्पप्रभवान् कामांस्त्यक्त्वा सर्वानशेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः। सङ्कल्पप्रभवान् कामांस्त्यक्त्वा सर्वानशेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः। सङ्कल्पप्रभवान् कामांस्त्यक्त्वा सर्वानशेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः।